ॐ प्रत्यङ्गिरा नमः ॐ ॐकाररूपिन्यै नमः ॐ यै नमः ॐ विश्वरूपायै नमः ॐ विरूपाक्षप्रियायै नमः ॐ जटाचूटधारिन्यै नमः ॐ कपालमालालङ्कृता नमः ॐ नागेन्द्रभूषणाय नमः ॐ नागयज्ञोपवीतधारिण्यै नमः ॐ सकलराक्षसनाशिन्यै नमः ॐ श्मशानवासिन्यै नमः ॐ कुञ्चितकेशिन्यै नमः ॐ कपालखड्वाङ्गधारिन्ये नमः ॐ रक्तनेत्रज्वालिन्यै नमः ॐ चतुर्भुजा यै नमः वो चन्द्रसहोदरजय नमः ॐ ज्वालाकरालवदना नमः ॐ भद्रकाल्यै नमः ॐ हेमवत्यै नमः ॐ नारायनसमाश्रिता यै नमः ॐ सिंहमुखा नमः ॐ महिषासुरमर्जिन्यै नमः ॐ धूम्रलोचना नमः ओं शंकरणवल नम ओम नमः नम कृपा कृपारूपि नम ओम कृष्णांगर्जय नम ओम प्रेतवाहनाय नम ओम प्रेतभोजि िवाग्रहवल्लभा नम ओम पंच प्रेतासना जय नम ओं महाका नम ओं वनवासी नम ओं हणिमादिगुण आश्रया ओम रक्त ॐ प्रत्यङ्गिरा नमः ॐ ॐकाररूपिण्यै नमः ॐ यै नमः ॐ विश्वरूपायै नमः ॐ विरूपाक्षप्रियायै नमः ॐ जटाचूटधारिन्यै नमः ॐ कपालमालालङ्कृता नमः ॐ नागेन्द्रभूषणाय नमः ॐ नागयज्ञोपवीतधारिण्यै नमः ॐ सकलराक्षसनाशिन्यै नमः ॐ श्मशानवासिन्यै नमः ॐ कुञ्चितकेशिन्ये नमः ॐ कपालखट्वाङ्गधारिन्ये नमः ॐ रक्तनेत्रज्वालिन्यै नमः ॐ चतुर्भुजा यै नमः ॐ चन्द्रसहोदर यै नमः ॐ ज्वालाकरालवदना नमः ॐ भद्रकाल्यै नमः ॐ हेमवत्यै नमः ॐ नारायणसमाश्रिता यै नमः ॐ सिंहमुखा नमः ॐ महिषासुरमर्जिन्यै नमः ॐ धूम्रलोचना नमः ओं शंकरणवल्लभा नम ओम लक्ष्मीवाणीसेताय नम ओं कृपारूपि नम ओं कृष्णांगर्ज नम ओं नमः नम ओं प्रेतभोजिज नम ओवाग्रहवल्लभा नम ओम पंच प्रेतासनाय नम ओं ओम ओनवासीय नम ओम अणिमादिगुण आश्रया जय नम ओम रक्त ॐ प्रत्यङ्गिरा नमः ॐ ॐकाररूपिण्यै नमः ॐ ओङ्कारप्रिया नमः ॐ विश्वरूपायै नमः ॐ विरूपाक्षप्रियायै